सुस्वागतम द्वितीय दिनस्य। सर्वे एतत् नूतनाः आगताः अद्य कृपया एतत् स्वीकुर्वन्तु। ये ये नूतनाः आगताः करपत्रं नूतनाः न्यू पीपल् आगताः दोस् हु हव् कम् न्यू करपत्रं हैंड बिल् अस्तु। अत्र ह्यः न नीतवती आनीतवती Let it be so. अत्र अन्तिम पुटं पश्यन्ति अत्र पश्यन्तु अत्र अकारान्त पुल्लिङ्गः इति अस्ति प्रथमः। मया उक्तं ह्यः पुल्लिङ्गः भवति चेत् अकारान्त 90% नामपदाः अकारान्ते भवति। तस्मात् अकारान्त पुल्लिङ्ग शब्दस्य अत्र अस्ति। यदा कदापि अकारान्तस्य उपयोगं करणीयम् अत्र पश्यन्तु। अनन्तरं पश्यन्तु अकारान्त नपुंसकलिङ्ग सि फलम् इस् फल इम् इस् अटाच्ड् सो नपुंसकलिङ्गं पुस्तकम् उपनेत्रं फलं वृक्षं न गृहं चित्रम् इत्यादि एतत् सर्वम् एतत् उपयोगं कर्तुं शक्नुमः। द्वितीय मित्रम् अनन्तरम् आकारान्तस्त्रीलिङ्ग मया उक्तं स्त्रीलिङ्गं सर्वम् आकारान्ते भवति इति। तस्मात् आकारान्तस्त्रीलिङ्गस्य अत्र अस्ति तत् दृष्ट्वा वयं वक्तुं शक्नुमः यदि आवश्यकम्। आकारान्तस्त्रीलिङ्गः अनन्तरम् ईकारान्तस्त्री अहम् उक्तवान् स्त्रीलिङ्गे आकारान्त ईकारान्त अत्यधिकम् अस्ति इति। तस्मात् आकारान्तस्य अस्ति ईकारान्तस्य अस्ति इट्स् पर्याप्तम्। एतत् यदि वयं पश्यामः पर्याप्तं तस्मात् ईकारान्त। अनन्तरं किम् अस्ति भवा तत् ते ता एतत् एते एतत् सर्वम् अस्माभिः सर्वनामपदम् इति प्रोनौन्स् रिफ्लेक्सिव् प्रोनौन्स् इति वदन्ति किल उपयोगाय भवति समवन् एव्रीवन् आल् देट् तत्र सर्वम् अस्ति। अत्र द्वितीयपङ्क्त्यां यदि पश्यन्ति भवन्तः तत्र तत् पदस्य अस्ति तस्य उपयोगम् एते अस्माभिः दृष्टं सः एषः एवं तदर्थम् उपयोगाय भवति। तत्र तत् अस्ति एतत् अस्ति एषः पुल्लिङ्गे अनन्तरं कः प्रश्नस्य कः आवश्यकं कः एषः कः भवतः पिता एवमस्ति किल तस्मात् सर्वम् अत्र अस्ति। ककारस्य प्रश्नस्य उपयोगाय भवति ककारस्य। अनन्तरं सा स्त्रीलिङ्गं सा एषा सा इत्यादि अस्माभिः दृष्टं तत् अस्ति। एषा अपि अस्ति समीपे दूरे सा दूरे एषा समीपे तस्मात् उभौ अपि अत्र अस्ति। द्वितीयपङ्क्त्यां यदि पश्यन्ति भवन्तः तत्र कः इति पुल्लिङ्गः का इति स्त्रीलिङ्ग तत्सर्वम् अस्ति। अनन्तरं किम् इति अस्ति नपुंसकलिङ्गस्य नपुंसकलिङ्गस्य प्रथमाविभक्ति द्वितीया विभक्ति एव ज्ञातव्यं तृतीय आरभ्य पुल्लिङ्गवत् इट्स् लैक् पुल्लिङ्ग सो फस्ट् टू ओन्ली विल् चेञ्ज् नपुंसकलिङ्गं दट्स् वै यु सी ओन्ली टू एण्ट्रीस् तृतीया विभक्ति आरभ्य पुल्लिङ्गशब्दं यादृशं करणीयं तादृशमेव करणीयं तस्मात् तत्र द्वयमेव अस्ति तत्र पश्यन्तु। एतत् सर्वं नपुंसकलिङ्गस्य अस्ति। अनन्तरं भवान् कः इति तस्मात् भवान् भवति उभौ अस्ति तत्र पश्यन्तु भवान् शब्दस्य अस्ति भवती शब्दस्य अस्ति अन्तिमे अहं महादेवः
अहम इति अस्ति किल ऐ प्रथम पुरुष उत्तम पुरुष इति प्रथम पुरुष न संस्कृत भाषायां फर्स्ट पर्सन इज कॉल्ड उत्तम पुरुष ही शी थर्ड पर्सन इज कॉल्ड प्रथम पुरुष यू इज कॉल्ड मध्यम पुरुष सो एतत् उत्तम पुरुष अहम ऐ आंग्ल भाषायां फर्स्ट पर्सन इति वदामः यदि भवन्तः एतत् जानन्ति पर्याप्तम् एतत् न्यूनात् न्यूनम् एतत् पर्याप्तं तदर्थमेव अहं दत्तवान् तत् अहं किञ्चित् वक्तुम् इष्टवान् एतस्य उपयोगम् अस्माभिः प्रथमाविभक्ति षष्ठीविभक्ति एकवचनं बहुवचनम् अस्माभिः कृतं ह्यः किञ्चित् पुनस्मारणं कृत्वा अग्रे गच्छामः किञ्चित् पुनस्मारणं कुर्मः भवती का भवती का अहं बाला भवतः नाम किम् भवतः नाम किम् हा उत्तमम् भवती का उत्तमम् भवत्याः नाम किम् भवत्याः नाम किम् मम नाम श्रीधृति उत्तमम् भवतः नाम किम् भवान् कः उत्तमं भवान् इत्युक्ते अहं भवति भवतः इत्युक्ते मम भवति षष्ठी षष्ठी प्रथमा प्रथमा तादृशमेव भवतः नाम किं मम नाम अजित् अजितः अजित् इति न वदतु आङ्ग्लभाषायाम् अजित् भवतु संस्कृतभाषायां पुल्लिङ्गस्य विसर्गः भवति अजितः पर्याप्त पुनर्स्मारणम् अभवत् भवती का भवती का मम नाम उत्तमं वाक्यमेव भवती का सी इफ ऐ आस्क हू आर यू यू डोंट से माय नेम इज यू से ऐ एम आङ्ग्लभाषायां किं भवति अहं पृच्छामि हू आर यू तस्य उत्तरम् अहम् इति वदति किल ऐ एम सो वन् सो अहम् उत्तरे वदतु सा अक्षरा अस्ति श्रुतवन्तः सा अक्षरा उच्चैः वक्तव्यम् उत्तमं भवतः नाम किम् तस्य नाम आर्य एतस्य समीपे अस्मि एतस्य नाम भवतु किञ्चित् अवगतं प्रथमाविभक्ति षष्ठीविभक्ति किञ्चित् अस्माभिः ज्ञातम् अहं पुनरेकवारम् अत्र लिखामि स्मरणं भवति प्रथमाविभक्ति फस्ट् पर्सन् उत्तमपुरुष अहं तस्य प्लूरल् आवां वयं वयं तत्र अस्ति यदि भवन्तः पश्यन्ति वयं सर्वे संस्कृत अभिमानिनः वयं सर्वे वि आल् अहं वयं भवान् भवन्तः अत्र पश्यन्तु भवान् भवन्तः सर्वे जानन्ति भवन्तः भवती स्त्रीलिङ्गस्य भवत्यः भवत्यः भवत्याः न भवत्य उच्चारणशुद्धम् आवश्यकं किमर्थं किमर्थं ते भवत्याः इति अन्यम् अस्ति पञ्चमी षष्ठीविभक्ति प्रथमा यदि भवती पश्यति तत्र भवत्याः इति भवति तत्तु अन्यत् भवत्यः भवत्यः एतत् सर्वं प्रथमाविभक्त्यां एकवचनं बहुवचनं सिङ्गुलर् प्लूरल् तत्र मध्ये द्विवचनम् अस्ति तस्य अहं न पाठयामि किमर्थम् इत्युक्ते वयम् अधिकं यदि वयं नूतनपदानि किञ्चित् कन्फ्यूषन् भवति तस्मात् अनन्तरं भवन्तः पश्यन्तु कष्टं न पदस्य रूपं ज्ञातव्यं तावदेव अहम् इति पदस्य षष्ठी किं भवति मम तस्य बहुवचनम् अस्माकम् इति अस्ति अस्माकम् आचार्यः महादेवः इति वक्तुं शक्नुमः अवर् टीचर् इस् महादेवन् फार् द पर्पस् तादृशम् अस्माकम् इस् अवर्स् mine and ours plural asmakam sahakutumanam iti sankalpam kurvanti kila tadeva bhavan etasya
भवतः नाम किम् इति अस्माभिः पृष्टम्। एतस्य बहुवचनं भवताम्, भवती, भवत्याः नाम किम्, भवती एतस्य षष्ठी, दिस् इस् सिक्स्थ्, दिस् इस् फस्ट्, भवत्याः अत्र पश्यन्तु एतस्य अधिकम् उपयोगं न कृतवान्, तस्मादेव अत्र अद्य किञ्चित् स्मारयामि। यदि प्लूरल् आवश्यकम् उपयोगं कर्तुं शक्नुमः। किञ्चित् पुनर्स्मारणं कृत्वा नूतनविषयान् अद्य वयं प्रति गच्छामः। यत् अस्माभिः ह्यः दृष्टमेव, समीपे, दूरे, यत् समीपे अस्ति एषः, एषः रामकुमारः मम समीपे अस्ति, सः गणेशः दूरे अस्ति, एषः रामकुमारः, सः गणेशः, एषः राजेशः, सः गोविन्दराजः दूरे अस्ति, एषः सः, पुल्लिङ्ग, स्त्रीलिङ्ग, एषा, एषा सा श्रीधृति दूरे अस्ति, श्रा सा श्रीधृति, एषा अक्षरा समीपे इति चिन्तयन्तु। एतत् पुस्तकं समीपे अस्ति, मम समीपे अस्ति नपुंसकलिङ्गम्, एतत् पुस्तकं, तत् पुस्तकम्, एतत् सर्वम् एकवचनं। बहुवचने किं भवति? बहु पुस्तकानि सन्ति इत्युक्ते एतानि, तानि, समीपे एतानि, दूरे तानि, तदपि अस्माभिः ह्यः दृष्टम्। पुल्लिङ्गस्य समीपे बहुवचनं, पुल्लिङ्गस्य दूरे बहुवचनं, स्त्रीलिङ्गस्य समीपे बहुवचनम्, एतत् सर्वं बहुवचनं। किञ्चित् एतस्य पुनरेकवारं वयम् उदाहरणं पश्वा दृष्ट्वा अग्रे गच्छामः। ततः वयं मध्ये आरम्भं कुर्मः, सन्दीपः आरभ्य वयम् एवं गच्छामः, मध्ये आरभ्य, सन्दीप आरभ्य। किं वदति? समीपे अस्ति, वदतु। एषः, एषः गणेशः समीपे अस्ति। नपुंसक मिनि नपुंसक बहुवचनम्, एकं पुस्तकम्, एतानि, एतत् पुस्तकं, बहूनि पुस्तकानि समीपे अस्ति, एतानि न समीपे अस्ति, तत् बिकम्स् तानि, समीपे एतत् बिकम्स् एतानि, समीपे अधिक, अत्र बहवः पुस्तकानि सन्ति किल, एतानि पुस्तकानि, समीपे नपुंसकलिङ्ग बहुवचनं, अवगतम्? अनन्तरं भवान् वदतु। सः दूरे अस्ति, समीपे न, इतः दूरे अस्ति, सः कृष्णः। महोदय वदतु। सः नेता, सः लाल् बहदूर शास्त्री, एषः गान्धी। अत्र आगच्छ, अत्र आगच्छ, रिसर्वेशन्। एते बहवः सन्ति, एते वा ते दूरे सन्ति, ते, ते नेतारः, नेतृ नेतारः, ऋकारान्त, नेतृ इति एण्डिङ्ग् इस् ऋ, पितृ पितरः, एवं निखिल, एते नेतारः, वाणिज्यनेतारः, बिस्नेस् लीडर्स्,
सह दूरे अस्ति तस्मात् सह आंजनेय एषः अस्माकं भारतदेशस्य प्रधानमंत्री दीर्घं वाक्यं वक्तुं प्रयत्नं कुर्वन्तु एषः भारतदेशस्य प्रधानमंत्री नरेन्द्र मोदी तदपि वक्तुं शक्नुमः अत्र आगच्छतु सह पूर्व वित्त मंत्री यकोपि है उक्तवन्तः पूर्व वित्त मंत्री पुरातन वित्त मंत्री सह पुरुष उत्तम वदतु इदानीं सह अपि पुरुष अन्यत् वदतु एषः पुरुष नाम अन्यत् किमपि वदतु द्राविडः राहुल द्राविडः क्रीडा नायकः स्पोर्ट्स लीडर मिल्का सिंह महोदय मिल्का सिंह सह दूरे अस्ति तस्मात् सह अनन्तरं माइकल जॉर्डन जॉर्डन विल से जॉर्डन व्याकरण शुद्धता भवति एते बहवः सन्ति समीपे उत्तमं बहवः सन्ति तस्मात् एते एते छात्राः बालकाः अनन्तरं हिन्दे पुरतः गच्छ बहवः सन्ति ते सर्पाः तत्र सर्पः इति एक पदमस्ति नागः इति अन्यः पदमस्ति उभोपि अन्यथा भवति भगवद्गीतायां यदि पश्यन्ति सर्पाणां वासुकी अस्मि नागानाम् अनन्तः इति श्लोकः अस्ति तत्र भेदः अस्ति एते तदपि वक्तुं शक्नुमः तत्र सर्पः इत्युक्ते सिङ्गल् हूड् नागः इत्युक्ते मोर् देन् वन् हेड् इति वदन्ति तथैव मुख्यभेदः इति एतत् सर्वे सर्पाः एव नागाः न सर्पाः एव नो नागा इस् मल्टिपल् हा कार्तिकः ते अश्वाः दूरे अस्ति ते अश्वाः एते छात्राः सर्वं सहायं वदति एते छात्राः स्टूडेण्ट् छात्रः इस् स्टूडेण्ट् प्लूरल् छात्राः हा उत्तमं प्रश्नं प्रायः तत्र पद्धतिः एषा अस्ति यदि मिक्स् अभवत् पुल्लिङ्गस्य बहुवचनमेव प्रयत्नं कुर्वन्ति इट् लुक्स् मेल् चौनिस् बट् दट्स् अ प्राक्टीस् यदि 20 लेडीस् अण्ड् 21 जेन्स् आर् देर् पुल्लिङ्ग बहुवचनमेव उपयोगं कुर्वन्ति तादृशस्य पद्धतिः एव नो यदि लिङ्गस्य उपयोगं करणीयं लिङ्गस्य उपयोगं करणीयं यु केन् से प्रजाः प्रजाः न्यूट्रल् भवति परन्तु तस्य प्रश्नः तु अन्यत् यदि महिलाः पुरुषाः सन्ति अधिकतया कीदृशस्य लिङ्गस्य प्रयोगः पदस्य प्रयोगं मेड् इट् डिफ्रेण्ट् तत्त्वा प्रजाः तु अन्यपदं परन्तु यदि तादृशस्य क्लेशः अस्ति महिलाः सन्ति पुरुषाः सन्ति कीदृशस्य लिङ्गस्य उपयोगम् अस्माभिः करणीयम् इति प्रायः प्रश्नः भवति पुल्लिङ्गस्य इति नियमः टु वर्ड्स् पृथक् पृथक् करणीयम् अन्यथा वक्तव्यम् तस्मात् पुनर्स्मारणं कुर्मः समीपे एकः अस्ति एषः वदामः
बहवः सन्ति एते वदामः दूरे एकः अस्ति सः वदामः बहवः सन्ति ते वदामः एतत् सर्वम् अत्यावश्यकं तदर्थं किञ्चित् मन्दवेगेन अहं गच्छामि इतोपि वाक्यप्रयोगार्थम् आवश्यकं भवति तस्मात् हा कुत्र अस्माभिः भवति एषा कालीमाता किमपि वदामः कालीमाता ईश्वरी तत्र स्त्रीलिङ्गम् इतः परं स्त्रीलिङ्गस्य उपयोगं वयं प्रयत्नं कुर्मः एषा समीपे अस्ति इति कारणेन एषा सिंहवाहिनी सम्बडी सर् किं वक्तव्यम् एषा वक्तनीयं सा वक्तव्यं किं वदति एषा वा सा वा सा दूरे अस्ति सा सा दूरवाणी दूरवाणी तत्र तथैव तत्र एतत् किञ्चित् अस्माभिः अभ्यासं करणीयं सी अवर् मेण्टल् माडल् तत् यदि वयं टेलिफोन् पश्यामः न्यूट्रल् जेण्डर् इति वदामः संस्कृते तदा कदापि न चिन्तयन्तु वस्तुं दृष्ट्वा लिङ्गस्य निर्णयं न कुर्वन्तु पदं दृष्ट्वा लिङ्गस्य निर्णयं कुर्वन्तु यदा अहं करवाणी सेल्फोन् हेण्ड्फोन् दूरवाणी ईकारान्त भवति चेत् स्त्रीलिङ्गमेव हिन्दीभाषायामपि तादृशमेव भवति लेखनी स्त्रीलिङ्गमेव गाडी स्त्रीलिङ्गमेव तस्मात् तादृशस्य कल्पनां न कुर्वन्तु वस्तुं दृष्ट्वा लिङ्गनिर्णयं न कुर्वन्तु पदं पश्यन्तु पदस्य अन्तं किम् अस्ति इति पश्यन्तु तदर्थमेव वारं वारम् अहं वदामि अकारान्तपुल्लिङ्गः आकारान्तस्त्रीलिङ्गः ईकारान्तस्त्रीलिङ्गः इति तस्मात् तत् दूरवाणी दूरवाणी इति यदा वयं शृणुमः तत्क्षणे एव अस्माभिः ज्ञातव्यम् एतत् स्त्रीलिङ्गपदम् इति सा तस्मात् सा दूरवाणी एतत् भाषायाः पद्धतिः एषा अस्ति पद्धतिः स्त्रीलिङ्ग तस्मात् एषा इति अहम् उक्तवान् भाषयन् इति न वक्तुं शक्नुमः एतत्तु दूरवाणी मोमेण्ट् इट् इस् दूरवाणी युवर् जेण्डर् इस् फिक्स्ड् एतत् एषा माला एषा माला अनन्तरं वदतु ते पुल्लिङ्गं भवति स्त्रीलिङ्गस्य पश्यन्तु पुल्लिङ्गः भवति ताः अत्र पदं पश्यन्तु ताः भवति पुल्लिङ्गस्य बहुवचन स्त्रीलिङ्गस्य बहुवचनं ताः ताः कुञ्चिकाः कुञ्चिका इस् की कुञ्चिकाः मेनिकीस् अनन्तरं पश्यन्तु अत्रापि कुञ्चिका इति तत् न्यूट्रल् जेण्डर् न कुञ्चिका इति कारणेन तत् स्त्रीलिङ्गम् अभवत् तत् सदा चिन्तयन्तु पदस्य अन्तं दृष्ट्वा अस्माभिः लिङ्गस्य निर्णयं करणीयम् अन्यथा न सा सरस्वती दूरे अस्ति इति कारणेन सा एताः बहुवचनस्त्रीलिङ्गं समीपे तत्र निर्णयत्रयं करणीयं लिङ्गस्य निर्णयम् अभवत् स्त्रीलिङ्गं समीपे वा दूरे वा इति अस्माभिः निर्णयम् इट्स् वेरि लाजिकल् संस्कृतभाषा सर्वत्र लाजिक् एव यदि लाजिक् क्रमेण अस्माभिः क्रियते तर्हि एव्रिथिङ्ग् विल् पेटर्न् अस्माकं मनसि एव अस्ति यदि एतत् अहं पश्यामि तत्र विषयद्वयं
त्रयम् अस्माभिः निर्णयं करणीयं. लिङ्गं किम् इति स्त्रीलिङ्गम् अभवत्, समीपे अस्ति वा दूरे अस्ति वा? समीपे अस्ति. एकवचनं वा बहुवचनं वा? तर्हि अवर् प्रोग्राम् विल् टेक् अस् टु ओन्ली वन् वर्ड्. एताः बालिकाः. इदानीमेव उक्तवान् किल, कुञ्चिका इति भवति आकारान्त पुल् विल् बि आल्वेस् स्त्रील. तदेव महोदय अपि पृष्टवती, अहं विस्तरेण तस्य उत्तरं दत्तवान्. तस्मात् वस्तुं दृष्ट्वा निर्णयं न करोतु, पदस्य परिचयः आवश्यकं. तदर्थमेव पदस्य अहं तत्र न लिखितवान्. यदि भवन्तः प्रयत्नं कुर्वन्तु इति कारणेन प्रत्येकस्य पदस्य नाम न लिखितवान् एव. किमर्थं ते भवन्तः चिन्तयन्तु, मनसि स्पष्टतया भवति इति कारणेन अहं प्रत्येकस्य पदस्य नाम तत्र न लिखितवान्. किम् इत्युक्ते न्यूट्रल् जेण्डर्. इम् इम् अतः एकम् अस्ति तत्र अकारान्त नपुंसकलिङ्ग इति पदम् अस्ति अत्र. सर्वं पुस्तकं फलं फलस्य उपयोगं तत्र उदाहरणं दत्तवान्. प्रायः मोस्ट्लि इट्स् आल् मेजारिटि. ऐ एम् टाकिङ्ग् ओन्ली मेजारिटि, नो एक्सेप्शन्स् आर् देर्. तस्मिन् विषये वयम् इदानीं न चिन्तयामः. भाषायाः दृढीकृत्वा अनन्तरम् एतस्मिन् काम्प्लिकेशन्स् विषये अहं वयं चिन्तयामः. अस्तु, स्त्रीलिङ्ग स्त्रीलिङ्ग ईकार स्त्रीलिङ्ग लक्ष्मी पार्वती सरस्वती. इम्कार न अकार एव. नपुंसकलिङ्गस्य अकारस्य अन्तिम इं भवति सदा. फल एव, फलस्य नपुंसकं फलं भवति. अत्र पश्यन्तु अकारान्त, अत्र पश्यन्तु अत्र लिखितमस्ति अकारान्त नपुंसकलिङ्ग फलशब्दः. इट् इस् अकारान्त but napumsakalingam is always indicated mostly by im, an ending of im. Ha, evam bhavati. Ha, saka ha naam vadatu bho sa karina महिला चलचित्र नायिका चलचित्र प्रसिद्ध चलचित्र नायिका करीना. हा इदानीं तादृ वयम् इदानीं प्रयोगस्य विषये अहं न इदानीं न पाठयामि. भाषायाः ज्ञानं भवतु. Use your discretion. सः पृच्छति यदि प्रौढः उत्तमपुरुषः उत्तममहिला समीपे अस्ति, वयं बहुवचनस्य उपयोगं कुर्मः, कृपया कुर्वन्तु. तस्मिन् विषये अहं न ऐ एम् नाट् स्टापिङ्ग्. किञ्चित् भाषायाः अहम् इदानीं पाठयन् अस्मि. यदि करिणायाः महान् मम गौरवः अस्ति, अहं ताः करिणा इति वक्तुं शक्नोमि. ऐ विल् पुट् अ प्लूरल् यूसेज् भवतु. तस्मिन् विषये प्रयोगविषये इदानीम् अधिक प्रयत्नं न करिष्यामि. भाषायाः अवगमनं भवतु इति प्रयोगस्य वयं चिन्तयामः. यत् उचितं तत् कुर्मः. उचितप्रयोगस्य विषये इदानीं वयं न पाठयामः. वयं भाषायाः ज्ञानं प्राप्नुमः, कथं वा करणीयमिति, तत् अनन्तरं वयं कुर्मः. इतः आरभ्य वदतु. एताः, एते इत्युक्ते पुल्लिङ्गं भवति. एताः महिलाः. अनन्तरं साहिति वदतु कुत्र. एषा महिला. सा तत्र लक्ष्मी इति न वक्तव्यम् इति भवतः तत् सम्यक् जानामि. भाषायाः प्रयत्नमेव कुर्मः तावदेव.
अन्यथा न चिन्तयन्तु। सत्यं ताः महिलाः, ताः महिलाः दूरे सन्ति, सा पीटी उषा, साइना, साइना क्षम्यताम्, अध्यापिका, अध्यापकः पुल्लिंगं भवति, अध्यापिका आकारान्त स्त्रीलिंग, सो अध्यापक, अध्यापक इज द रूट, अध्यापकः इति वयं कुर्मः पुल्लिंगः भवति, अध्यापिका कुर्मः स्त्रीलिंग, रूट इज द सेम, अकारान्त, अकारान्तः भवति पुल्लिंगः, आकारान्तः भवति स्त्रीलिंगः, तस्मात् तस्मिन् विषये सदा चिन्तयन्तु। अध्यापिका, नायिका, नायकः, नायिका, शिक्षिका, शिक्षकः, छात्रा इज अ न्यूटर स्टूडेंट, छात्रा अपि वक्तुं शक्नुमः, छात्रः पुल्लिङ्ग, छात्रा स्त्रीलिङ्ग, देयर फुल ऑफ गर्ल स्टूडेंट्स वी कैन से छात्रा, छात्राः। सा पीटी उषा इदानीम् आगतवती, पीटी उषा, तस्मात् समीपे एकवचनम् एषा भवति, समीपे बहुवचनम् एताः भवति, दूरे एकवचनम् सा भवति, दूरे बहुवचनम् ताः भवति। तत् गृहं, नपुंसकलिङ्गः, तत् गृहं, तत् एतानि, समीपे एतत्, क्षम्यताम्, एतत् गृहं समीपे अस्ति, संस्कृत, संस्कृतभाषा एषा अस्ति, एतस्य नूतनपदम् अस्माभिः निर्माणं कर्तुं शक्नुमः, तन्तुकण्डं, कण्ड इस् अ बंडल, तंतु इज अ थ्रेड, तंतुकंठम इति वक्तुं शक्नुमः संस्कृते, यदि कञ्चित् वयं जानीमः, वी कैन मैन्युफैक्चर, उचितः प्रयोगः एव, तत्र असमीचीनं न, तंतु इज थ्रेड, यदि वोकैबुलरी किञ्चित् अस्ति अस्माकं, किञ्चित् कथं वा एतत् योजनीयम् इति जानीमः, तावदेव आवश्यकं संस्कृते, अन्यत् सर्वम् अस्माभिः कर्तुं, कंठम इज एक्चुअली तानि वस्त्राणि, वस्त्रं, वस्त्राणि, तानि वस्त्राणि, many ways, etat chitram, if you want to take it as a photo, ekavachanam bhavati, etat chitram, yadi photo bhavati, etat chitram, friends bhavati, etani mitrani, chintayantu, et avashyakam tad vadatu bhavantah, mitram is a napumsaka word, mitraha means surya, सा पृष्टवती ह, चिन्तय, एतत् प्रायशः एतत् दोषाः भवेयुः, मित्रः फ्रेंड्स न, मित्रः मीन्स् सूर्यः, फ्रेंड्स इत्युक्ते मित्रं, नपुंसकलिङ्गं, सा पृष्टवती ह, एतादृश दोषाः स्युः, सम्यक् चिन्तयन्तु, मित्रः इत्युक्ते सूर्यः, फ्रेंड न, मित्रं इत्युक्ते फ्रेंड, मित्रम् इति कारणेन नपुंसकम् अभवत्, तस्मादेव वस्तुं न पश्यन्तु, पदस्य अन्तं पश्यन्तु, मित्रं, मित्राणि, सखा, सखा, सखी, आकारान्त, सखा इस आकारान्त पुल्लिङ्ग, किञ्चित् अन्यथा भवति, सकन्, सकन् शब्दस्य तत्तु अन्यत् चिन्ता न, सखा अस्ति,
तानि उपनेत्राणि, दूरे अस्ति, तानि उपनेत्राणि, एतस्य नपुंसकं वदतु, एतत् समीपे अस्ति, एतत् एकवचनं वक्तव्यम् अस्ति, चित्रम् उद्यानम्, उद्यानम् वन् गार्डन्, एतत् उद्यानम् वक्तुं शक्नुमः, उद्यानम् पुष्पवनम्, एतानि पुष्पाणि, बहवः पुष्पाः, बहूनि पुष्पाणि सन्ति, तस्मात् बहुवचनं वक्तव्यं चेत् एतानि पुष्पाणि, वृक्षः, वृक्षः पुल्लिङ्गः, पुल्लिङ्ग, तानि पात्राणि, तानि औषधानि, औषधम्, औषधानि, औषधम् मेडिसिन्, औषधानि बहूनि सन्ति इति कारणेन, एतानि औषधानि, तत् यन्त्रं, सर्वासु भाषासु अस्ति, यन्त्रमेव, यन्त्रं मिशिन्, तत् यन्त्रम्, दर्पणम्, मिरर् इस् दर्पणम्, मिरर् इस् दर्पणम्, एतत् दर्पणम्, दर्पणम् इत्युक्ते मिरर्, लुकिङ्ग् मिरर्, दर्पणम्, एतत् दर्पणम्, पदस्य नाम अहं तत्र न लिखामि, किमर्थम्, अस्माकं स्मारणीयम् इति कारणेन, कङ्कतानि, तानि कङ्कतानि, दूरे अस्ति, तानि कङ्कतानि, एतानि, उत्तमम्, एतानि पुस्तकानि, विद्युत् व्यजनम्, इलेक्ट्रिक् फ्यान्, विद्युत् पदद्वयम् अहं निर्माणं कृतवान्, विद्युत् व्यजनम्, विद्युत् व्यजनं कम्पौण्ड् वर्ड्, तत् विद्युत् व्यजनं, दूरे अस्ति इति कारणेन तत् नपुंसकलिङ्ग भवति, तत् विद्युत् व्यजनम्, अत्र बहवः उदाहरणाः सन्ति, तदर्थमेव अहं तत् धृतवान्, यत्र कुत्रापि पश्यन्तु, अनन्तरं यदि वाक्यं वक्तव्यं भवन्तः एतत् स्वीकृत्य एकम् उपयुज्य वाक्यं वदन्तु, तदर्थमेव अहं दत्तवान्, वोकाबुलरि बिल्डिङ्ग्, तदर्थमेव एतत् पुस्तकं, सर्वत्र उदाहरणानि बहूनि सन्ति, तदर्थमेव एतत् पुस्तकम् अनन्तरं वयम् उपयोगं कुर्मः तस्य, चित्रं, पेण्टिङ्ग्, चित्रम् इति वक्तुं शक्नुमः, तत् चित्रं दूरे अस्ति, तस्मात् यदि नपुंसकलिङ्गम् एवं भवति, समीपे एतत् एकवचनम्, एतानि बहुवचनं, तत् दूरे, तानि बहुवचनं, सम्यक् अवगतम्, एतस्य उपयोगं भवति, यदि वाक्यं वदतु इति अहं वदामि, एतस्य उपयोगं भवति एव, तदर्थमेव एतत् सर्वम् अस्माभिः कृतम्, एतस्य वयं गच्छामः, किञ्चित् अग्रे गच्छामः, न आवश्यकं, नूतनं वयं पठामः अद्य, अत्र का ककारस्य प्रश्नः भवति, एतावत् प्रश्नः न भवति, इदानीं प्रश्नम् अपि कर्तुं शक्नुमः, तदर्थं कः पुल्लिङ्गस्य ईक्वलेण्ट् वन् टु वन् मेपिङ्ग्, सः कः, सा का, तत् किं, प्लूरल् ते के, ताः काः, तानि कानि, सर्वं समानमेव, ककारस्य उपयोगं कुर्मः, प्रश्नः भवति,
यदा कदापि प्रश्नः अपि अवतिं भवान् कः इति अहं पृष्टवान् भवती का इति पृष्टवान् यदि प्रश्नस्य ककारस्य आवश्यकं भवति बहवः ककाराः सन्ति वयं पश्यामः कुत्र कदा कथं सर्वं ककारे एव अस्ति प्रश्नस्य सदा ककारः भवति किञ्चित् वयं पश्यामः एतद् वयं जानीमः किञ्चित् पश्यामः यदि पुरुषस्य विषये पुल्लिङ्गविषये अस्माभिः प्रश्नः प्रष्टव्यं कः भवति एकवचनं यदि स्त्रीलिङ्गस्य प्रश्नः भवति का भवति एकवचनं अनन्तरं नपुंसकलिङ्गं भवति तत् एतत् तस्य किं भवति एतस्य बहुवचनमपि वयं जानीमः ते एते इति कारणेन प्रश्नः के भवति ताः एताः भवति इति कारणेन काः भवति ईक्वलेंट् समानमेव तानि एतानि इति कारणेन कानि भवति कानि पुस्तकानि आवश्यकानि सर्वम् एकस्मिन् समानतया अहं पृच्छामि पश्यन्तु कानि पुस्तकानि आवश्यकानि वाट् बुक्स् यु आर् रिक्वैर्ड् कानि इस् अ क्वश्चिन् पुस्तकानि avashyakani avashyaka is also must accept in gender lingam and number gender case and number yeshayo prayatna avashyakam sanskrita bhashayam yatkimupi vadam vadamah visheshana padasya sarvam samanataya bhavitavyam kinchi prayatnena bhavati arambhe ashuddhata bhavati chintam na karotu chintam astu ashuddhataya bhashanantu bhashayantu anantaram shuddhata bhavati प्रयत्नं करणीयम् अस्माभिः नो चेत् भाषायाः वर्धनं कदापि न भवति तस्मात् एतत् शुद्धवाक्यं वा इति कदापि न चिन्तयन्तु झटिति किमपि वदन्तु अहं तस्य निवारणं करिष्यामि अवगमनं भवति अग्रे गच्छामः एवं अहं वदामि पुल्लिङ्ग एकवचन अत्र किं कीदृशस्य पेटर्न् अस्ति तादृशस्य पेटर्न् एव अस्ति अत्रापि अत्र आकारन्त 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 तकारन्त तकारन्त मकारन्त अभवत् भवतु किञ्चित् एकारन्त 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 आह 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 एवम् आनि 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 एवं भवति हा एवम् इस् लैक् दिस् हा सर्वम् अग्रे वयं निश्चयेन पश्यामः एव इदानीं बहवः बहवः इति अहम् उपयोगं कुर्वन् अस्मि तत् शृण्वन्तु भवतः अपि किञ्चित् स्फुरति वयं सर्वे जानीमेव संस्कृतभाषा अन्यभाषायामपि अस्ति एव तस्मात् यदि अहं संस्कृते एव वदन् अस्मि केवलं भवन्तः शृण्वन्ति दशदिनानि यावत् प्रतिदिनं सार्ध एकघण्टां भवन्तः शृण्वन्ति भवतः भाषाज्ञानम् अधिकं भवति एव किमर्थम् इत्युक्ते कनेक्षन्स् भवति एतादृशं कनेक्षन्स् भवति एवं भवति एव इदानीं वयं प्रश्नं कुर्मः तत्र एकं स्वीकृत्य तस्य उचितपदं ततः स्वीकृत्य वयं वदामः ततः वयं जयराम महोदय ततः वयं प्रारम्भं कुर्मः कः इतः किम् कः धेनुः धेनुः इस् स्त्रीलिङ्ग धेनुः स्त्रीलिङ्ग न भवति सत्यं धेनुः न कः सर्पः कः सर्पः वक्तुं शक्नुमः भवान् कः मयूरः भवान् वदतु किं नगरं नगरमस्ति वा अत्र अस्ति किं नगरं भवान् वदतु का महिला कः लेखकाः इस् स्त्रीलिङ्गबहुवचनं काः ओ काः लेखकाः रमेश इतः एकं स्वीकरोतु अतः एकं स्वीकृत्य वदतु रमेश हा
कौ नास्ति अत्र अहं द्विवचनं न उपयोगं कृतवान् एकवचनं बहुवचनमेव के इत्युक्ते स्त्रीलिङ्ग पुल्लिङ्गस्य बहुवचनं के तस्मात् तत्र पुल्लिङ्गस्य बहुवचनं किमपि स्वीकरणीयं के वीराः वीराः सन्ति के वीराः कानि पुष्पाणि कानि पुष्पाणि कः विद्यालयः उत्तमं गोविन्दराज महोदय किं नगरम् उक्तं किं नूतनं किमपि वदतु किं युतकं किं युतकं भवान् वदतु किं लेखनी स्त्रीलिङ्गं भवति तस्मात् किं न भवति का लेखनी अवगतं का लेखनी भवान् कानि पुष्पाणि सूत्राणि सरि ओके सूत्राणि सूत्रं सूत्राणि का अङ्गुली का अङ्गुली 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 इस् स्त्रीलिङ्गम् एक ईकार अन्त सो का अङ्गुली कार्तिक् कः विद्यालयः का शाटिका अवगतं का स्टाण्ड्स् फार् अ क्वश्चिन् रिलेटिङ्ग् टु स्त्रीलिङ्गस्य पर्सन् अण्ड् तादृशं न चिन्तयन्तु अन्यभाषाद्वारा न चिन्तयन्तु का इत्युक्ते यत्किमपि स्त्रीलिङ्गपदम् एकवचनमस्ति ते तस्य उपयोगाय तदर्थमेव एतद् वयं कुर्वन्तः स्मः तत् किम् इस् नाट् टु अन्यस्य एतस्य सम्बन्धः एव नास्ति काः महिलाः काः महिलाः का बुद्धिः बुद्धिः स्त्रीलिङ्गं का बुद्धिः केन काः कुञ्चिकाः स्त्रीलिङ्गं काः कुञ्चिकाः अवगतं सो प्रश्नस्य अपि लिङ्गस्य वचनस्य एकवचनं वा बहुवचनं वा चिन्तनीयं लिङ्गं विचिन्त्य कः वा का वा के वा कानि किं के वीराः वीराः पुल्लिङ्गस्य बहुवचनं तस्मात् के वीराः लेखकाः लेखकाः स्त्रीलिङ्गस्य बहुवचनं लेखः अपि लेखकः भवतु उभौ अपि समानमेव तत्र भवतु भवतु अस्ति उभौपि उभौपि युतकं मीन्स् अत्र यत्र कुत्रापि भवति अत्र युतकम् इत्युक्ते शर्ट् युतकं किं युतकम् एकमेव युतकानि न युतकं नपुंसलिङ्गे एकवचनं तस्मात् किम् एव भवति अवगतं किं युतकम् एकनिमिषम् नो धेनु स्त्रीलिङ्ग धेनु स्त्रीलिङ्ग किञ्चित् तादृशस्य भेदः अस्ति तस्मिन् विषये अधिक चिन्तयन्तु न चिन्तयन्तु वयं भाषायाः किञ्चित् दृढीकुर्मः अनन्तरम् एतस्मिन् विषये स्पष्टता भवति एव एतत् स्त्रीलिङ्गं का धेनुः तत्र लेखकाः उभौ अपि अस्ति लेखका तस्य बहुवचनं लेखकाः लेखकः तस्य बहुवचनमपि सो उभौ सो इट् इस् काण्टेक्चुवल् के लेखकाः अपि भवति काः लेखकाः अपि भवति यदि सर्वे लेखकाः महिलाः भवति काः भवति सर्वे लेखकाः पुरुषाः भवति के लेखकाः भवति कानि पुष्पाणि उत्तमम् अस्तु लेखनी पुल्लिङ्गं वा स्त्रीलिङ्गं वा नपुंसकलिङ्गं वा लेखनी स्त्रीलिङ्ग इत्युक्ते किं वक्तव्यं का लेखनी
तस्मात् एव सर्वत्र सदा सर्वत्र लिंगस्य निरूपणम् वचनस्य निरूपणम् नो व्हाट पेन नॉट क्रूज राइटिंग व्हाट पेन कालेखनी विच पेन विच यू नो तस्मात् एव आंग्ल भाषायां विच पेन भवति अत्र विच स्त्रीलिंगस्य का भवति एवम् अस्तु अग्रे गच्छामः महिलाः अस्तु सी एतावत् षष्ठी विभक्ति वयम् एवमेव दृष्टवन्तः षष्ठी विभक्ति एवमेव दृष्टवन्तः परन्तु षष्ठी विभक्ति रामस्य कर्तुं रामः इति तस्य षष्ठी विभक्ति रामस्य भवति कृष्णः इति तस्य तत्र पश्यन्तु षष्ठी विभक्ति पश्यन्ति अकारान्त पुल्लिङ्ग तत्र फस्ट् तत्र षष्ठी विभक्ति पश्यन्ति रामस्य सो षष्ठी विभक्ति इस् आल् देट् कनेक्टेड् टु एन् आब्जेक्ट् सम्बन्धविषयः तत्र पूर्णं वाक्यं वदन्तु हनुमान् रामस्य दासः तत्र एकं मुख्यविषयं मया वक्तव्यमासीत् मम नाम महादेवः इति अहम् उक्तवान् ह्यः आरभ्य एतदेव वयं कुर्मः संस्कृते भवतु अन्यभाषायामपि भवतु क्रियापदं विना वाक्यस्य पूरणं न भवति इस् इट् नाट् अत्र क्रियापदमेव नास्ति वास्तविकतया एवं वक्तव्यमस्ति मम देव महादेवः मम नाम महादेवः अस्ति इति वक्तव्यम् अस्ति इति क्रियापद इस् देर् इस् मै नेम् इस् परन्तु अस्ति न उपयोगं कृतम् अस्माभिः किमर्थम् इत्युक्ते संस्कृतभाषायाम् एषा अस्ति यदा कदापि क्रियापदस्य उपयोगं न आवश्यकं वि केन् गेस् तस्मादेव अहं न उक्तवान् मम नाम भवान् कः अस्ति इति मया प्रष्टव्यं भवान् कः इति उक्तवान् अस्ति इस् अण्डर्स्टुड् अत्रापि हनुमान् रामस्य दासः अस्ति इति वक्तव्यं यदा कदापि क्रियापदस्य उपयोगं न कृतमपि असमीचीनम् इति न वदामि इम्प्लिसिट् परन्तु सर्वत्र इम्प्लिसिट् न भवति इफ् समबडी इस् रन्निङ्ग् यु हेव् टु यूस् अ करेक्ट् वर्ड् फार् रन्निङ्ग् यु केनाट् इम्प्लिसिट् कर्तुं न शक्नुमः अस्ति इम्प्लिसिट् भवति एव तस्मात् सम्पूर्णं वाक्यं वक्तव्यं चेत् हनुमान् रामस्य दासः अस्ति इति वक्तव्यम् अस्ति इस् इम्प्लिसिट् तस्मात् क्रियापदं नास्ति वर्ब् नास्ति तथापि असमीचीनं न चिन्तयन्तु मनसि परन्तु स्पष्टतया वक्तव्यं चेत् मम नाम महादेवः अस्ति इति अहं वक्तव्यं प्रत्येकस्य भवान् कः अस्ति The asti is understood because without a verb no sentence can be written in any language minimum karta kriya pada avashyakam the doer and the act is required to write a sentence tatra asmi aham mahadevah asmi no aham mahadevah asmi satyam asmi satyam tatra etadrisham vayam pashyama राजीवस्य गृहं षष्ठी विभक्ति राजीवस्य गृहं राजीवः राजीवस्य कृष्णः कृष्णस्य रामः रामस्य राजीव्स् हौस् इति वदामः किल आङ्ग्लभाषायां राजीवस्य गृहं सो इदानीं षष्ठी विभक्ति एव वयं कुर्मः परन्तु नामपदम् उपयुज्य प्रत्येकस्य नामस्य षष्ठी विभक्ति अकारान्तपुल्लिङ्गस्य षष्ठी विभक्ति भवति एतत् सर्वम् अकारान्तपुल्लिङ्गस्य षष्ठी यत्किमपि अकारान्तः भवति आ एण्डिङ्ग् अट् आ अण्ड् पुल्लिङ्ग षष्ठी विल् बि आल्वेस् लैक् दिस् रामस्य दासः राजीवस्य गृहं शिवस्य देव एतत् चित्रम् उदाहरणार्थम् अहं स्थापितवान् शिवस्य देवालयः
शिवास टेम्पल इति वदामः किल आङ्ग्लभाषायां शिवस्य शिवः शिवस्य कुमारस्य लेखनी दिस पेन इज कुमार्स पेन कुमारस्य लेखनी एषा कुमारस्य लेखनी सा एषा समीपे दूरे यत्किमपि भवतु सः वदति मम गृहस्य कुञ्चिकाः अत्र पश्यन्तु मम अपि षष्ठी उभौ षष्ठी उपयोगं कृतवान् एनी नंबर आफ् षष्ठी केन् बी यूज्ड् नो मै ब्रदर्स् फ्रेंड्स् डाटर्स् टीचर्स् एवं वदामः किल सर्वं षष्ठी एव मम पुत्रस्य अध्यापकस्य पत्न्याः एवं भ्रातुः तस्मात् सः द्विवारम् उपयोगं कृतवान् मम गृहस्य मम इति षष्ठी अहं पदस्य षष्ठी मम गृहस्य कुञ्चिकाः उत्तमम् अहं मम अत्र स्थापितवान् तत्र केवलं षष्ठी अत्र एव भवति मम अहं पदस्य षष्ठी मम उपनेत्राणि एतानि मम उपनेत्राणि अहम् उपनेत्रं सदा नष्टं भवति तस्मात् मम समीपे पञ्च उपनेत्राणि सन्ति फस्ट् फ्लोर् मध्ये एकम् उपनेत्राणि तत् नष्टं भवति ग्रौण्ड् फ्लोर् मध्ये अन्यत् उपनेत्राणि कार्यालये उपनेत्रद्वयं सर्वं नष्टं भवति तस्मात् मम उपनेत्राणि पञ्च उपनेत्राणि सदा भवति षष्टिद्वयम् उपयोगं कृतवान् कृष्णस्य पुत्रस्य अध्यापकः एनी नंबर आफ् षष्टि केन् बि यूस्ड् बिकास् वी वाण्ट् टु कम्युनिकेट् कृष्णस्य पुत्रस्य कृष्णः इति पदस्य षष्टि कृष्णस्य पुत्र इति पदस्य षष्टि पुत्रस्य सो कृष्णास् सन्स् टीचर् अध्यापिका इस् अ सिक्स्थ केस् विभक्ति इन् नौन् संस्कृतभाषायां यदा कदापि नौन् उपयोगं कुर्मः तस्य विभक्ति अत्यावश्यकम् अन्तिम कक्षायाम् अहं तस्मिन् विषये विस्तरेण वदामि किमर्थम् आवश्यकं तस्य किं प्रयोजनम् इति अन्तिमे वदामि इदानीं षष्ठी इत्युक्ते रिलेटेड् टु संथिङ्ग् रिलेटेड् टु सो मम इस् मै रिलेटेड् टु मैन् कृष्णस्य विच् मीन्स् रिलेटेड् टु कृष्ण पुत्रस्य रिलेटेड् टु यदा कदापि तत् रिलेशन् विषये अस्माभिः वक्तव्यं षष्ठी आवश्यकं षष्ठी विभक्ति षष्ठी इति किमर्थम् अहं वदामि इत्युक्ते अत्र षष्ठी भवति इट् इस् सिक्स्थ् इन् द आर्डर् एतत् सर्वं षष्ठी विभक्ति इति वदामः सिक्स्थ् केस् आङ्ग्लभाषायां सिक्स्थ् केस् इति वदन्ति आरं वेट्रुमै अस्तु पिता पिता शब्दस्य ऋकारान्त पिता शब्दस्य षष्ठी विभक्ति पितुः भवति सो मम पितुः कार्यालयः मै फा मै मै इट्सेल्फ् इस् सिक्स्थ् केस् फादर्स् इस् अनदर् सिक्स्थ् केस् मम पितुः कार्यालयः You have Dvitiya, Tritiya, We are introducing one after the other, don't worry. Yet asmavi jnatam tasmin vishaye chintayam, sarvam bhavati eva. Pita iti rkaranta. Pitru sabdasya prathama vibhakti pita bhavati. Tasya sashti pituhu bhavati. जनकस्य इति पिता ऋकारान्त न आवश्यकम् अकारान्त सा वदति सः संस्कृत अध्यापिका तस्मात् सर्वम् अकारान्तस्य कन्वर्षन् करोति जनकः इति वदतु जनकस्य दट्स् वै ऐ एम् सेयिङ्ग् वित् अकारान्त यू केन् डू संस्कृत फार् अबौट् 10 इयर्स् देन् लेट्स् वरि अबौट् अदर्स् यु हाव् टु मेनुफ्याक्चर् अ वर्ड् एण्डिङ्ग् वित् आ समीचीनं भवति अस्तु इदानीं स्त्रीलिङ्गस्य पश्यामि आकारान्तस्त्रीलिङ्ग अञ्जना अञ्जनायाः अत्र अस्ति आकारान्तस्य याः भवति
టెర్మినేషన్ షష్ఠీ విభక్తి ఏతసరం ఏకవచనం బహూన ఏకవచనం అంజనాయాః పుత్రః స్త్రీలింగస్య ప్రయోగః ఇదానీ అంజనాయాః రమాయాః మాలాయాః అక్షయాయాః అక్షయాయాః యా ద్వివారం ఆగంతవ్యం అక్షయాయాః మాలాయాః రమాయాః అలంకృతాయాః ఆకారంత ఈకారాంత ఇన్ ఈకారాంత ది ఈ ఇస్ నాక్డ్ ఆఫ్ లక్ష్మి ఇన్ లక్ష్మి రిమూవ్ ఈ లక్ష్ ఇమ్ దెన్ యాహ లక్ష్మ్యాహ అత్ర పశ్యంతు ఈకారాంతస్య కథం భవతి ఇది అత్ర పశ్యంతు లక్ష్మి ఇది ఐఎమ్ లుక్ అస్తి లక్ష్మీ ఇతి పదం అస్తి లక్ష్మీ ఇస్ ఈక్వల్ టు ల ఇక్ష్ ఇమ్ ప్లస్ ఈ ఐ స్ప్లిట్ ఇట్ ఇంటు టు ఇదానీం కం కిం కరోమి ఏతస్య నిష్కాస్య త్రో ఇట్ సో లక్ష్ ఇం యాహ లక్ష్మ్యాహ ఈకారంతస్య దూరీకృత్వా యాహ ఆకారంతి అప్పటి తాదృశమే కృతవంత మాలా ప్లస్ యాహ మాలాయాహ అంజనా ప్లస్ యాహ అంజనాయాహ సో ది ఎండింగ్ ఇస్ యాహ షష్ఠీ విభక్త్యాం ఏవం భవతి సాహిత్యాహ సాహితీ సాహిత్యాహ దేవ్యాహ దేవీ దేవ్యాహ దేవ్యాహ దేవాలయః దేవి నో నో లుక్ అట్ దే యు ప్లస్ ఈ రిమూవ్ ఇట్ అండ్ పుట్ సో దేవ్యాహ ఇట్స్ అ సింపుల్ ఈక్వేషన్ పశ్యంతు దేవి ఐఎమ్ రిమూవింగ్ ద ఈ ఇది అహం ఈ దూరీకరోమి అవశిష్టం కిం అస్తి దే ఇవ్ ఈ దూరీకృతం దే ఇవ్ అటాచ్ యాహ దేవ్యాహ ఏవం భవతి లతాయాహ లేఖని తస్యాహ తస్యాహ కుంచికాహ కోపి తత్ర మహిళ అస్తి తస్యాహ కుంచికాహ తా ఇతి పదస్య తా ఏతా ఇతి అస్మాభిః జ్ఞాతం తా ఏత ఇదానీం తస్యాహ ఏతస్యాహ సమీపే ఇత్యుక్తే ఏతస్యాహ దూరే అస్తి చేత్ తస్యాహ సమీపే అస్తి చేత్ ఏతస్యాహ దూరే అస్తి చేత్ తస్యాహ సమీపే పురుష అస్తి చేత్ ఏతస్య దూరే అస్తి చేత్ తస్య తాహ ఇతి తస్య షష్ఠీ పశ్యతు తస్యాహ సత్యం సా ఏషా సా గౌరీ గౌర్యాహ ఈజ్ గాన్ గౌర్ ఇస్ రిమైనింగ్ గౌర్యాహ గౌర్యాహ ఉపనేత్రాని గౌర్యాహ షష్ఠీద్వయం రమాయాహ పుత్ర్యాహ షష్ఠీద్వయం స్త్రీలింగస్య ద్వయం రమా తస్య షష్ఠీ పుత్రీ తస్యాహ షష్ఠీ రమాయాహ పుత్ర్యాహ అధ్యాపిక రమాస్ డాటర్స్ టీచర్ పుత్రీ పుత్ర్యాహ నైవ పుత్రీ పశ్యంతు అత్ర పుత్రీ పూ ఇత్ అండ్ ఇర్ ప్లస్ ఈ రిమూవ్ దిస్ యాహ పుత్ర్యాహ తదపి వక్తుం శక్నుమః రమాయాః పుత్రస్య
प्रत्येकस्य षष्ठी उपयोगं करणीयम् इफ रमा सन्स टीचर मध्ये पुल्लिंगं भवति रमायाः पुत्रस्य अध्यापक तदपि पुत्र्याः पुत्री पुत्र्याः पुत्रस्य पुत्रस्य माता मातुः पिता पितुः माता मातुः माय मदर्स ऑफिस मातुः तत्र षष्ठी पश्यतु मातुः ऋकारान्त मातृ माता तत्र न भवेत् पुस्तके एतस्मिन् पुस्तके भवेत् एतस्मिन् पुस्तकेपि अन्ते अस्ति लास्ट् फोर् पेजेस् इस् देर् ऋकारान्त भवति माता शब्दस्य भवति पश्यन्तु यदा यत्र कुत्रापि भवति माता शब्दस्य मातुः मम सहोदर्याः सहोदरी सहोदरी सिस्टर् ईकारान्त सहोदर्याः मातु दट् ऋकारान्त मातृ दट् एण्डिङ्ग् इस् ऋ दट् वर्ड् मातृ इस् कमिङ्ग् फ्रम् ओहो हा एक्साक्ट्लि सत्यम् अग्रजायाः अनुजायाः एल्डर् सिस्टर् यङ्गर् सिस्टर् अग्रजा इस् वन् हू इस् बोर्न् अहेड् आफ् मी एल्डर् यङ्गर् अनुजा अग्रजः एल्डर् ब्रदर् अनुजः यङ्गर् ब्रदर् अनुजा यङ्गर् सिस्टर् अग्रजा एल्डर् सिस्टर् पश्यन्तु अकारान्त भवति पुल्लिङ्गः भवति आकारान्त भवति स्त्रीलिङ्गः भवति सो ब्रदर् सिस्टर् इस् आपरेटेड् ओन्ली वित् द एण्ड् अग्रजः अग्रजा anujah anuja ending is very important if you get the ending lot of words will come ek nimisham drop asya is a middle ha that is called a compound word samasa pada idi then it is a single word it's not a separate word वृत्तस्य वृत्त वृत्त इति मुकुन्दमलायं भवति तत् समासपदं विच् मीन्स् यु टेक् सेवरल् वर्ड्स् अण्ड् कम्बैन् अण्ड् मेक् अ सिङ्गल् वर्ड् औट् आफ् इट् वेन् यु मेक् सेवरल् वेन् यु टेक् सेवरल् वर्ड्स् अण्ड् कम्बैन् इन् टु वन् वर्ड् आल् विभक्ति विल् बि ड्राप्ड् इन् बिट्वीन् विभक्ति विल् बि ड्राप्ड् रमायाः पति विल् बिकम् रमापति द याः विल् गो that samasa in samasa all these vibhakti will go the pradipadika the root noun root will be attached the noun root will be attached to get one more noun root tad tar sambhavati but the name will add again ha eva equation vadami उदाहरणम् अति आवश्यकम् अनन्तरम् अहं वदामि सः पृष्टवान् इति कारणेन इदानीम् अहं तस्य निवारयामि तत्र रमापति इति रमापतिः इति अस्ति दिस् इस् अ सिङ्गल् वर्ड् बट् दिस् इस् अ वर्ड् विच् हेस् कम् फ्रम् टु वर्ड्स् रमायाः पतिः Now I want to combine these into a single word. Yesterday I showed you can combine many nouns and make one noun, compound word. So, yada kadapi vayam samasam kurmaha, first thing is we'll remove that termination. This ramayaha is a suffix. Yesterday I said suffix bhavati iti. Yaha is the suffix. Suffix for what? For rama. So, remove all the suffix. That noun root alone, rama. Patihi, there is a suffix. It's a prathama vibhakti. That's why the visarga is coming. Remove the visarga. What you get is pati. Now you take noun root from here. Noun root itaha swikritya yojayatu. That becomes rama pati. This is a noun root now. This is a root. Ikaranta strilinga. Hari sabdavat. So now you can put it into prathama ditya evam. In other words, A plus some suffix X1, B plus some suffix X2, when you combine, etat nishkasayatu, you get AB,
now on which you can operate a suffix now. Tasma deva antime tasya bhavati. Chinta mast anantaram ayam pashyam. Wonderful, you can say that. It's a samasa pada. Ramaputri is a single word now. Ramaputri is a single word. Tasya sashti vibhakti ramaputriya. Sanskrite bhagavaga shlokaha etadrisha yo bhavati. You have to attach all and make a compound word. See, lambaha udaraha. Lambodaraha. Lambaha udaraha. So lambodara. That is the root. Lambodarasya sashti, lambodarasya. That root, now you can operate whatever suffix you want. Sya is a suffix. But yet bhavata uktam uttama. I am not introducing that straight away. Simply we are going. Huh? Astu. No, Rama is a lady. Ramayaha patikila. Mahilayaha, sashti ubhakti, anjanayaha. Latayaha. So Ramayaha pati. One? Kunchika. Tatra bahuvachanasya, tasya bahuvachanasya visheshana asti. Etasya bahuvachanam va, single ekavachanam va iti. We are talking only about her, no, not about the object. So you have to ask whether this is singular or plural. Tat kimapi bhavatu. Visheha tatra na, visheha etasya sambandha, tasya sambandha na. Shashti kasya sambandha, tasya vachanam pashyantu. Etat ekavachanam eva, Gauri eka eva. Tatra tasyaha itukte eka eva. Tasyaha kunchikaha bahuni bhavantu, bahavaha bhavantu tatra. So if there is one key, we can tell tasyaha kunchikaha. Kunchika. Kunchika. Tasya bhagavachanam kunchikaha. Akaranta strilinga. Pati. Is it masculine or feminine? Pati is a masculine. It's a masculine. Is it an exception when E is for Hari Shabda Hasti, Kinchit Beda Hasti, Tata Happy, Hari Shabda Pashanti Dani, Hari Shabda Hasti, Ikaranta Strilingati, Atrabati, Tesun Pustake, Kinchit Beda Hasti, Tasunshi Dani, Vaina Chintayama. Ah, Idani Madantu Atra Prashna Hasti, Uttaram Dada de Kopi, Sampurna Vakim Vaktoyam. Mahatma Gandhi Bharata Deshasya Pita Asti Asti Api Vaktavyam. Mahatma Gandhi Bharata Deshasya Sashti Vibhakti Bharata Deshasya Mama Deshasya Mama Deshasya Uttamam. He is in a great mood today. Two Shashtis you are seeing. Mama Deshasya Pita. Tat Rahul Dravidasya Chitram Asti. Rahul Dravidasya Chitram Asti. Evam. Iti means thus. Oh, Bhavatyaha Sahodari, Aham Na Jatavan. Esha Karina Tasyaha Sahodri. In Kimavi Avashyakam Chet Tam Pruchatu. Tasyaha Sahodri Asti. She says Karina is her sister. Uttama Vakyam. Good humor also. Very good. Esha Kasyaha Sahodri Iti Aham Na Janami. So tasya uttaram pashyantu, adantu uttaram. Lakshmyaha patihi kaha. He says Lakshmyaha patihi Lakshmipati. Lakshmipati. Uttamam. Samasam krutavan. Vishnuhu. Lakshmyaha patihi Vishnuhu bhavati. Saha vadati. Lakshmyaha patihi Lakshmipatihi bhavati. Uttamam eva. Samasam. Ganesha kasyaha putra hai?
पार्वत्याः गणेशः पार्वत्याः पुत्रः गणेशः गौर्याः पुत्रः न अत्र अहं स्त्रीलिङ्गे पृष्टवान् तस्मात् स्त्रीमेव वदन्तु यद् भवता उक्तं सत्यं परन्तु प्रश्नः स्त्रीलिङ्गे अस्ति कस्याः कस्य इति अहं न पृष्टवान् कस्याः इति पृष्टवान् अवगतम् हा स्त्रीलिङ्गप्रयोगः अस्ति कस्य पुत्रः इति अहं पृच्छामि महेश्वरस्य किमपि वक्तुं शक्नुमः स्त्रीलिङ्गप्रयोग अनन्तरं यः कोऽपि जानाति वा अहं न जानामि श्वः अन्वेष्य आगच्छन्तु एता एषा राणी मुखर्जी हू इस् दिस् कस्य चलचित्रस्य नायिका नायकी नायिका वक्तव्यं नायकी न हिन्दी चलचित्रस्य इति उक्तवती भवतु नायिका नायकी न नायिका नायकी अपि पुष्पस्य नाम किम् एतस्य एतत् एतत् पुष्पस्य नाम किम् एतस्य पुष्पस्य नाम किम् एतस्य पुष्पस्य नाम डेसि डेहिलिया किमपि अस्तु किञ्चित् वयम् इदानीं सम्भाषणं पश्यामः किञ्चित् अस्माभिः अवगतं षष्ठी विभक्ति इत्युक्ते किं कः कथं वा प्रयोगं करणीयम् इति अस्माभिः ज्ञातम् एकं सम्भाषणं पश्यामः इदानीं संस्कृतसम्भाषणं रमेशः फस्ट् केरेक्टर् इस् रमेश् रमेशः नमस्ते सुप्रभातं कुशलं वा कुशली भवान् कुशली वा आर् यु फैन् वा इस् अ क्वश्चन् टेग् तत्र कुशलम् इस् आरोग्यं कुशली इस् आर् यु ओन् इस् अ स्टेट् आफ् बीयिङ्ग् आल् रैट् ओन् इस् आर् यु आल् रैट् तस्मात् तस्य लिङ्गस्य एतत् लिङ्गं नास्ति स्त्रीलिङ्गस्य फार् द रीसन् ई सेड् नमः ते नमः ते आक्चुलि नमस्ते अभवत् नमः ते ते इस् द प्लूरल् हि हास् नो दट् प्लूरल् तुभ्यं ते सत्यं सत्यं रमेशः पृच्छति अन्यः कोऽपि अस्ति कृष्णस्य समीपे तस्मात् रमेशः अस्ति एषः कः तस्य कृष्णः उत्तरं ददाति एषः मम स्नेहितः श्रीधरः सो देर् आर् त्री पीपल् नौ रमेशः कृष्णस्य सम्भाषणं भवति कृष्णस्य समीपे अन्यः कोऽपि अस्ति तस्मात् रमेशः पृच्छति एषः कः सः उत्तरं ददाति एषः मम स्नेहितः श्रीधरः अवगतम् तदा श्रीधरः आगतः सम्भाषणे नमस्ते भवतः नाम किम् किमर्थम् इत्युक्ते श्रीधरः कृष्णस्य मित्रं सः रमेशः कः इति न जानाति तस्मात् पृच्छति भवतः नाम किम् रमेशः इति सः वदति रमेशः नौ ही इस् इन्ट्रोड्यूसिङ्ग् वन् मोर् पर्सन् रमेशस्य समीपे प्रकाशः अस्ति प्रकाशः रमेशस्य सहोदरः नो सः तस्मात् कृष्णं वदति एषः मम सहोदरः सो देर् आर् फोर् केरेक्टर्स् नौ पश्यन्तु कृष्ण इस् वोकेटिव्
संबोधन when you call hey krishna hey krishna krishna is vocative iti vadanti vocative case iti vadanti when you call somebody na sambodhana prathama iti vadanti tatra bhavati sambodhana iti hey hey iti bhavati na mitram iti padasya sambodhana mitra bhavati mitraha na tatra pashyantu visargaha nasti tatra मित्रम इति पदस्य हे मित्र वोकेटिव हे मित्र मित्र किम तत् पुस्तकम ही वाज कैरिंग अ बुक इन हिज हैंड किम तत् पुस्तकम व्हाट इज दिस बुक एतत् कथा पुस्तकम स्टोरी बुक एतत् कथा पुस्तकम यत् अस्माभिः ज्ञातं सर्वं संभाषणे आगतम इदानीं पश्यन्तु यत् अस्माभिः ज्ञातं सर्वम् अत्र सम्भाषणे अस्ति न न तस्य हस्ते अस्ति मम हस्ते नास्ति तस्मात् तत् उपयोगं करोति देट् किं तत् पुस्तकं किञ्चित् दूरः इति चिन्तयन्तु किं तत् पुस्तकं सः वदति एतत् बिकास् इट् इस् इन् मै हेण्ड् न तस्मात् सः उत्तरं वदति एतत् कथापुस्तकं समीपे दूरे Bhavatu. Bhavatu means let it be so. Bhavatu we will see after a few days. Don't worry. Huh? Bhavatu means let it be so. Astu. Let it be so. Bhavatu. Mama vilambaha jataha. Samayaha aditaha. Idavupi. Hyaha maya sam vismurtam. Aham sardha ashtavadana pariyantam gitavan. Ashtavadana pariyantam eva karaniyam asit. Class. I went up to 8:30. I completely forgot. Today we will close at 8. Don't worry. 8:30 only I said. I thought I said 8. No. First we said 8. Astu kinchidi avashyakam kinchidi agre gacham. Mama vilambaha jatah aham gacchami. Kriyapadasya upayogam na kritam. Vayam kurumah chinta mastu. Vayam anantaram pashyamah chinta mastu. Punaha milamah. We'll meet again. Punaha milamah. I go. लेट विलंब है जाता है सो रमेश अपि अस्तु पुनः मिलामः नाउ दे आर शेकिंग हैंड्स एंड गोइंग पुनः मिलामः एकं संभाषणम् अभवत् तत्र अस्माभिः यत् प्रयुक्तं यत् सर्वम् अस्ति भवान् कः भवतः नाम किं मम नाम एतत् किं तस्य एतत् एतत् सर्वम् अस्ति अत्र यत् अस्माभिः ज्ञातम् एतत् सर्वं सम्भाषणद्वारा इदानीम् एतस्य यः कोऽपि तत् अवगच्छन्ति किल ऐ थिङ्क् एनिबडि केन् अण्डर्स्टाण्ड् दि सम्भाषण नौ इट् मेक्स् सेन्स् तावत् दूरं वयम् आगतवन्तः दिन् हा प्रकाशतूष्णीं तत्र समीपे एव अस्ति तस्मात् दिनद्वये अस्माभिः एकं दशवाक्यानि ज्ञातुं शक्नुमः यु आर् नाट् लैक् दिस् यस्टर्डे अट् 6 o'clock Today you can make sense of these entire 10 sentences. Angi kurvanti? Tat sarvam kim iti asmabhi jnayate idanim. Dvivakye bhavan dvitiya vakye bhavan kushali tateva tat ani tas vishe idanina chintayate anantara I don't want to complicate okay. I'll have to explain it but I will not okay, I don't want to let's get it in a particular way anantara vayam tas vishe chin somebody asked I answered kushali is about you, are you okay kushalam is a state of being good being comfortable tadrisham etattu anyat is everything all right are you all right is everything all right is kushalam are you all right means now I am pointing to you tasmat kushali bhavati chintamas ha astu anyat ekam sambhashanam vayam pashyama I think we'll have two people come you two come so you will come you two come tatra yatra vakyam nasti bhavata vaktavyam vakyam you follow the conversation you will be number 1 you will be number 2 tatra 1 2 iti bhavati bhavati number 1 भवति नम्बर् टु तत्र किं वाक्यं नास्ति यत्किमपि वदतु उचितं वाक्यं सो इट् स्टार्ट्स् वित् नम्बर् टु
she says etat kim. Number 1 says etat asmakam kakshyayah samuha chitram. Kakshya, kakshyaya, class photo, samuha chitram, group photo, samuha chitram, kakshyaya samuha chitram. Avagatam? So you are now saying it is class photo. You ask what is it? You are saying this is our class group photo. Pashyama kutra gachati iti sambhashanam. She is asking now, who is to? You are to, no? Eshaka, Uttaram Vadatu. She is now pointing to somebody and says, Eshaka. Vadatu, Uttaram Vadatu. Kimapi Vadatu. She is asking, who is that? Kimapi Vakyam Vadatu, Samskrite. Esha? Esha Lakshmi. Yeah, Esha Lakshmi. She has now identified the person. Esha Lakshmi. Esha Mama Matuhu Snehita Snehiti. Both. Uttam. Sa. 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 Dure asti. Sa. Lakshmi. So, Sa Lakshmi. Eta, sa idani pruchati. Etasyaha mata kim karoti. Vadatu. Etasyaha mata kim. Lakshmiyaha mata kim karoti. Kimavi vakyam vadatu. Lakshmiyaha mata karyalaye karyam karoti samskritam patati. Kimapi vadatu. Lakshmiyaha mata adhyapika asti. Adhyapika asti. She is a teacher. Vaktam shaknomi. Nidram karoti. Dooradarshane teleserial. Dirga dirga mega serial iti vaktavyam kila bhavatu. Idanim sa pruchati saha. She is pointing to somebody now. Saha ka? Na sa tattu mahila eva vishwasam kurvantu. Saha ka? Saha sa sahana sa Sa Saraswati. Sa Saraswati. Esha Lakshmi. Esha Saraswati. Aham Samipe Asmi. Esha Lakshmi. Esha Saraswati iti vadati. Sarvam Vishwasam Kurundu. Sa Janati eva. Saraswati. It is pointing some man. No, it is. You have to look a little closer. Both. No, yadi aham samipe asmi, uttarasya bhava samipe astiva dure astiva iti. Tatra upavishya bhavati vadati sa saraswati iti. Aham samipe asmi iti karanena aham etat kritva sa esha saraswati iti vadami. Anantaram dasunushya vayam charcham kurumaha. Mahila va purusha va iti. Idanim sa pruchati tasyaha griham kutra asti. Where is her house? Saraswatyaha griham. JP Nagare asti. Sa vadati Saraswatyaha griham JP Nagare asti. Address asti. Bhavatu. Samipe asti. Yatra kutrapi asti. Tasyaha griham yatra kutrapi asti. IMB samipe asti. IMB ante IMB madhye asti. Astu anantaram idani sa pruchati saki means friend. She alone is your friend. Sa eva bhavatyaha saki kila. Is it not? These are all, you know. Aam na kim vadati. Aam sampurna vakyam vadatu. Aam sa eva mama iti vaktavyam kila. You are no kim vadati. Aam sa eva mama iti vaktavyam. Sa bhavatyaha iti prishtavati. Uttaram kim vadati.
मम इति वदति किल भवत्याः नाम किम् इत्युक्ते मम नाम इति वदति किल आम् सा एव मम सखी अस्ति न सा मम सखी न कोऽपि कर्तुं शक्नोति यू वांट टू बी फ्रेंड आर नॉट In, is it not? Is it all, you know, wa, kila, all these are, is it, kalu, there are all different things. There are tags, question tags. Nanu, different are there, kila, kalu, wa. Kim. Kim. Can I tell, Eva, Ama Mitra. Mama Mitra. Sa Eva, Aham Eva. You want to say you. सा एव मम मित्रं सखी मित्रं मित्रं इस् ओके सखी अत्र अस्ति मित्रमपि अस्तु शुभरात्रिः सो द कान्वर्सेशन् इस् ओवर् ओके गुड् नैट् इति वदति ओ इदानीं दशवादनं शी सेयिङ्ग् 10 o'clock Dashavadan, tomorrow or day after, we'll see only time and number. Okay. We'll juggle some time and number across the class. Tomorrow or day after, one of the days we will do. Dashavadanam, 10 o'clock. So, yes, what's the morning class in 10 o'clock? Shayanam karotu, Dashavadana pariyantam kurumah kaksham. Shayanam karotu. Go and sleep. Astu, shubaratri. Danyavada, upavishat. Uttamam. सो एतावत् पर्यन्तम् एतत् सर्वम् अस्माभिः ज्ञातं षष्टिविभक्त्याः प्रयोगः एतत् सर्वं तत्र लिखितवान् अस्मि एतत् सर्वम् अत्रापि अस्ति प्रश्नः अपि अस्ति कः कस्य कस्याः सर्वं ईक्वलेण्ट् आफ् आल् देट् इस् द क्वश्चिन् ककारस्य किं कानि के काः सर्वम् अस्माभिः ज्ञातम् इदानीम् एकम् इतोपि 10 minutes वयम् उपयोगं कुर्मः अनन्तरं वयं समापयामः किञ्चित् नूतनप्रयोगम् अद्य वयं निवेदनं कृत्वा श्वः तस्य पुनर्स्मारणं कुर्मः 10 minutes ओ तस् किञ्चित् वयं कुर्मः एतस्य उत्तरं वयं वदामः दशरथस्य पुत्रः कः दशरथस्य पुत्रः कः सम्पूर्णवाक्यं वक्तव्यं नो चेत् अभ्यासः न भवति एव रामः अस्ति दशरथस्य पुत्रस्य नाम किं षष्ठी उपयोगं कृतवान् दशरथस्य पुत्रस्य नाम रामः रामः अस्ति अस्ति इस् इम्प्लिसिट् कृष्णस्य माता का सम्पूर्णवाक्यं वदतु कृष्णस्य माता यशोदा अस्ति इम्प्लिसिट् न आवश्यकम् अस्ति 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 एव रामस्य पत्नी का सीता रामस्य पत्नी सीता सर्वं षष्ठी विभक्ति पश्यन्तु वि आर् रिलेटेड् टु संथिङ्ग् वि आर् रिलेटिङ्ग् टु भारतदेशस्य प्रधानमन्त्री कः भारतदेशस्य प्रधानमन्त्री नरेन्द्रमोदी महोदयः भारतक्रिकेट् गणस्य नेता कः महेन्द्रसिङ्ग् धोनी अस्ति त्री इडियट्स् चलचित्रस्य निर्देशकः कः निर्देशकः इस् डैरेक्टर् हिरानि न राजु हिरानि चोप्रा राजु हिरानि राजु हिरानि राजकुमार हिरानि
इज न्यूट्रल अदि किम बिकेम किम हां नाम इज बिकॉज़ दैट इज पॉइंटिंग टू द नेम इज पॉइंटिंग टू द नेम नो दैट इज किम द किम इज ओनली पॉइंटिंग टू द नेम नो हां एतस्य एतस्य पुस्तकस्य कुत्र एतस्य पुस्तकस्य मुख्य कथानायकः कः रामायणम् इति चिन्तयन्तु एतद् रामायणम् इति चिन्तयन्तु एतस्य पुत्रस्य मुख्य कथानायकः कः सम्पूर्णं वदन्तु एतस्य पुत्रस्य मुख्य कथानायकः रामः अस्ति भवतु भवतः क्रिकेट् क्रिकेट् इति एव तत्र किमपि अस्माभिः मेनुफ्याक्चर् कर्तुं शक्नुमः ऐ डोण्ट् वाण्ट् टु काम्प्लिकेट् कर्तुं शक्नुमः वयं किमपि उक्त्वा वेब्सैट् जालपुटम् इति वदन्ति एवं कर्तुं शक्नुमः भवतः अथवा भवत्याः डिपेण्ड् अपान् हूम् ऐ एम् आस्किङ्ग् गाढामित्रस्य गाढामित्र इत्युक्ते कः अर्थः गाढा इस् वेरि डीप् गाढा इत्युक्ते वेरि मम इति वक्तव्यं एकनिमिषं वदतु मम गाढा मित्रस्य नाम वट् एवर् इट् इस् किमपि अस्तु दमयन्त्याः पतिः कः एतत् सर्वं स्त्रीलिङ्गप्रयोगः दमयन्त्याः पत्नी कः दमयन्त्याः पतिः नलः अस्ति दमयन्ती दमयन्ती दमयन्त्याः देवक्याः पुत्रस्य नाम किम् देवक्याः अस्तु लक्ष्म्याः पतिः कः लक्ष्मीपति सम्प्रयुक्त लक्ष्म्याः पतिः कः विष्णुः लक्ष्म्याः पतिः विष्णुः सोनियायाः पुत्रः कः इति भवान् जानाति वा सोनियायाः पुत्रः कः इति भवान् जानाति वा आम् न अहं जानामि तस्य नाम एवं वक्तव्यम् आम् सोनियायाः पुत्रस्य नाम अहं जानामि तस्य नाम राहुल् गान्धी यत्र कुत्रापि सः गच्छति हास्यम् उत्पादयति तस्य नाम राहुल् गान्धी पुरुषः वा महिला वा ममापि सन्देहः अस्ति पुरुषः वा महिला वा भवतु एतस्याः लेखन्याः नाम किम् यत्कोपि एतस्य सर्वे जानन्ति प्रसिद्धः एव एतस्याः लेखन्याः नाम किम् ऐएम्बि नास्ति अत्र नास्ति रेनाल्स् 045 रेनाल्स् भवतु एवम् ऊर्मिळायाः पतिः रामस्य अनुजः एव तस्य नाम किम् ऊर्मिळायाः अनुजस्य रामस्य ऊर्मिळायाः पतिः रामस्य अनुजः नाम लक्ष्मणः भवतु कर्णाटकस्य राजधान्याः कर्णाटकस्य राजधान्याः नाम बेङ्गलूरु अस्ति अहं प्रश्नः न उत्तरमेव दत्तवान् साक्षात् अस्तु वयम् एतत् दृष्टवन्तः किञ्चित् उदाहरणं पुनरेकवारं स्थापयामि रामस्य मित्रं गुहः जनकस्य पुत्र्याः नाम सीता वर्णः नीलः ब्लू कलर् पुस्तकस्य कथानायकस्य नाम
अरविन्दः कोऽपि क्यारेक्टर् अस्ति इति चिन्तयन्तु. कथापुस्तकमस्ति, तत्र मुख्यनायकस्य नाम अरविन्दः इति चिन्तयन्तु. लक्ष्म्याः पतिः महाविष्णुः, सीतायाः मातृदेशस्य नाम विदेहः, तस्याः जननं तत्र जनकस्य विदेहः एव किल. पुस्तकस्य कथानायिकाः नाम चारुकेशी. अस्तु, एतत् सर्वं षष्ठी विभक्ति. सो अस्माभिः प्रथमा विभक्ति ज्ञातं, षष्ठी विभक्ति अपि ज्ञातम्. एतत् अन्यथा अहं पृष्टवान् अस्मि. नो, देर् आर् टु. नो, नायिका नायिकायाः, नायकः स्त्रीलिङ्ग पुल्लिङ्गः, नायिका अञ्जना अञ्जनायाः नायिकायाः, नायिकायाः भवितव्यं, नायिकायाः भवितं, तत्र टङ्कनस्य दोषः. इदानीं वयम् एतत् पुस्तके 5 चाप्टर्स् वि हव् डन्. तस्य किञ्चित् एक्ससैज् अस्ति, तत् अहं वयं पश्यामः. किञ्चित् एक्ससैज् वयं पश्यामः. होम्वर्क् न, इदानीं होम्वर्क् न कुर्वन्ति अहं जानामि, अत्रैव वयं कुर्मः. होम्वर्क् समाप्य गच्छामः. अस्तु, तत्पूर्वम् एतत् उत्तमं भवति. इतः वयम् आरम्भं कुर्मः. दिलीपः आरभ्य इतः एकं वाक्यम्, इतः एकं पदं स्वीकृत्य, इतः एकम् उचितं पदं स्वीकृत्य एवं वदन्तु. अर्जुनः षष्ठी विभक्ति. सहोदरः इस् ब्रदर्. अर्जुनस्य पत्र अस्तु पश्यन्तु. एतत् सर्वं षष्ठी विभक्त्यां वक्तव्यम्. एतत् षष्ठी विभक्त्याम् अर्जुनस्य सारथी, अर्जुनस्य सारथी कृष्णः अस्ति, एवं वक्तव्यम्. इतः एकं षष्ठी विभक्ति, मध्ये एकं पदं, कृष्णः अस्ति. यः कोऽपि भवान् वदन्तु, भोः भवान् वदन्तु. वसुदेवस्य कृष्णः अस्ति. यः कोऽपि भवान् वदतु. बलरामस्य सहोदरः कृष्णः अस्ति. भवती वदतु. कुचेलः अस्ति. एकनिमिषम्. कुचेलस्य मित्रं कृष्णः. उत्तमम्. कुचेलस्य मित्रं गाढामित्रं कृष्णः अस्ति. अनन्तरं मीरा, निखिल मीरायाः स्वामी कृष्णः अस्ति. देवकी, देवक्याः पुत्रः. भवती वदतु, इदानीं भवती वदतु. रुक्मिणी, रुक्मिण्याः पतिः. उत्तमं. रुक्मिण्याः पतिः कृष्णः अस्ति. भवती वदतु, भवती वदतु. एतस्य षष्ठी वदतु. मथुरापुरी, तस्य षष्ठी किं? मथुरापुर्याः नाथः, नाथः इति वयं चिन्तयामः. मथुरापुर्याः नाथः कृष्णः अस्ति. कंसः, कंसस्य, कंसस्य अरिः इस् द एनिमि. कंसस्य अरिः कृष्णः अस्ति. हा,
उत्तमम्, अग्रे गच्छामः। एतत् पुस्तके अस्ति, कुतः इतः अहं साक्षात् स्कानिङ्ग् कृतवान्, परन्तु एतत् न पृष्टव्यम्, अनन्तरं पश्यन्तु, अत्र एव पश्यामः। तत्र विशेषद्वयमस्ति। प्रथमः विशेषः, अस्माकं बान्धवाः तेषां सर्वम् अत्र अस्ति, पितुः पिता, एतत् सर्वं षष्ठीविभक्ति, सर्वं षष्ठीविभक्ति, पश्यन्तु, पितुः पिता, फादर्स् फादर्, पितुः पिता पितामहः, मा पितुः माता पितामही, मातुः पिता मातामहः, मातुः माता, एवं सर्वम् अत्र दत्तमस्ति। तत् एकम् अनन्तरं पश्यन्तु, सर्वं षष्ठीविभक्त्याम् अस्ति, आल् रिलेशन्शिप्स् आर् इन् वन् प्लेस्। वयं वाक्यं वदामः, वयं वाक्यं वदामः, अत्र पश्यन्तु, लवः दशरथः एतयोः सम्बन्धः कः? लवस्य पितामहः दशरथः, किल पितुः पिता, एषः एव। एवं वदन्तु, एतत् वदन्तु, लवः कौसल्या, लवस्य पितामही कौसल्या अस्ति, लवस्य पितामही, लव लव पितुः पिता रामः, रामस्य माता कौसल्या, तस्मात् पितामही, सम्बन्धः अत्र अस्ति। द्वितीयवाक्यं, कुशस्य जनकः रामः अस्ति, जनकः, जनकः, सारि, क्षम्यतां, मातामहः, अस्तु, क्षम्यतां, कुशस्य मातामहः, मातुः पिता किल जनकः, सीतायाः पिता, तस्मात् दशरथस्य लवस्य सम्बन्धः, कुशस्य सुमेधा मातामही, सीतायाः मातुः नाम सुमेधा अभवत्। अनन्तरं दशरथस्य अभवत्, दशरथस्य लवः, दशरथस्य पुत्रस्य पुत्रः, तस्मात् पौत्रः अभवत्, दशरथस्य पौत्रः लवः, ग्राण्ड् सन्, सन्स् सन्। अनन्तरं जनकस्य दौहित्रः, बिकास् डाटर् सन्, दौहित्रः, सर्वं षष्ठीविभक्त्याम् अस्ति, पश्यन्तु, सर्वं षष्ठीविभक्ति, एनिथिङ्ग् टु रिलेट् इस् षष्ठीविभक्ति, आल् रिलेशन्स् आर् एक्स्प्रेस्ड् इन् षष्ठीविभक्ति। जनकस्य दौहित्रः कुशः, अनन्तरं लक्ष्मणस्य सीतायाः सम्बन्धः, अनन्तरं भवन्तः पश्यन्तु, उदाहरणं प्रदर्शितवान्, तत् पुस्तके अस्ति, तत्र षष्ठीविभक्त्याः उत्तमः प्रयोगः अस्ति, अस्माकं बान्धवानां नामं सर्वम् अत्र अस्ति, तदपि पश्यन्तु, उपयोगाय भवति, सर्वं षष्ठीविभक्त्याम् अस्ति। अग्रे गच्छामः, अत्र यत् अस्ति तस्य षष्ठी करणीयम्। एतत् सर्वम् एतावत्पर्यन्तम् एकवचनम्, इदानीं बहुवचनम्, अत्र पश्यन्तु, बहुवचनं भवति, मेघः, मेघाः, मेघः अकारान्तपुल्लिङ्गः, तस्य बहुवचनं मेघाः, तस्य षष्ठी किं भवति इति पश्यन्तु, पुल्लिङ्गः, स्त्रीलिङ्गन, मेघानां, तत्र अकारान्तपुल्लिङ्गस्य षष्ठी पश्यन्तु भवन्तः, बहुवचनं मेघानां, मयूराः मेघानां गर्जनम् इच्छन्ति, दे लै दे हियर् दे लैक् बिकास् रैन् इस् गोयिङ्ग् टु कम् नो, सो द थण्डर्। पण्डितः, एतत् नपुंसकलिङ्गं भवति, तथापि पुल्लिङ्गवत्, तृतीय आरभ्य इट् ईस् लैक् पुल्लिङ्ग ओन्लि, नाटकम् इति नपुंसकलिङ्गं, नपुंसकलिङ्गस्य तृतीयाविभक्ति आरभ्य पुल्लिङ्गप्रयोगः एव, इट्स् सिम्पल्, यु डोण्ट् हव् टु वरि, प्रथमाविभक्ति द्वितीयाविभक्ति किञ्चित् अन्यथा भवति, तृतीयाविभक्ति आरभ्य साक्षात् पुल्लिङ्गस्य अकारान्तपुल्लिङ्गः, सो नाटकानां, नाटकानां, पश्यन्तु अत्र पुल्लिङ्गः बहुवचनं पश्यन्तु, नाटकानां,
नाटकस्य नाटकानां, मेघस्य मेघानां, एकवचनं बहुवचनं, एकवचनं बहु, इदानीं बहुवचनं। अनन्तरं बृहस्पतिः देवानां, प्लूरल्, एकः देवः, बहवः देवाः, एतत् सर्वं प्लूरल् अस्ति। प्लूरल् एतावत् न कृतवन्तः, तस्मादेव अहं प्रयत्नं करिष्यामि। तत्र अस्ति इति भवन्तः प्रथमपङ्क्त्यां पश्यन्ति, षष्ठी अत्र पश्यन्ति, आम् आम् इति सर्वम् आम् आम् इति टर्मिनेशन् भवति। प्लूरल् दट् इस् स्त्रीलिङ्गस्य द्वितीया विभक्ति, रचना रचनां, रचनानां न, रचनां रचना रचनाम् एवं भवति। अनन्तरं गोपालकः सज्जनाः सूक्ति, सूक्त्यः, सूक्त्यानां, सूक्त्यानां, ईकारान्त, यु नाक् आफ् द ई अण्ड् यानाम् इस् जस्ट् आडिङ्ग्, सूक्त्यानां, सूक्ति सूक्त्यानां, सूक्ति नाम सूक्ति, सारि हरि नाम हरिवत् भवतु, सूक्ति कुत्र अस्ति सज्जनाः, सम्यक् उक्तम् इस् सूक्तम्, that they remember good things, right things and so on, evam asti suktanam, gopalakah denu shabdasya pashyantu denunam bhavati denunam, gopalakah denunam palanam karoti pita vastunam, बहुवचनं तत् एकवचनं, दिस् इस् प्लूरल्, अत्र यत्र अस्ति एतस्य, एतावत्पर्यन्तं यत् दृष्टवन्तः इदानीं वयम् एतत्, एतत् सर्वं बहुवचनं, एकवचनं न, सर्वं बहुवचनं, षष्टि बहुवचनं, द लास्ट् कालम् that we are seeing in the sixth where, vayam karya kartrunam, rikarantasya bhavati kartrunam, kartarah kartrunam, kartru rikaranta, kartru kartrunam, kartarah pitru pitarah bhavati kila, netru netar, netrunam, kartrunam, pitrunam, matrunam, ऋकारान्तस्य सर्वं तादृशं भवति, एवं कर्तॄणां, कार्यकर्तॄणां वचनं शृणुमः, अहं गुरूणां, गुरुवः गुरूणां, उकारान्त गुरूणां, सो ऐ वास् ब्रिङ्गिङ्ग् ऋकारान्त उकारान्त, दीस् आर् सम् आफ् द कामन् थिङ्ग्स्, गुरूणां, यत् सर्वम् अत्र अस्ति यदि वयं दृष्ट्वा वयं गुरूणां, सभायां वाद्यं वाद्यानि वाद्यानां, सो मोमेंट यू से वाद्यानि यू हैव टू फाइंड आउट व्हाट इज द रूट, वाद्यं पुस्तकं पुस्तकानि, वाद्यं वाद्यानि, सो वाद्यानां, पुस्तकानां, उपनेत्राणां, गृहाणां, पुस्तकानि, पुस्तकं पुस्तकानि, पुस्तकानीनां, पुस्तकानां, तस्मादेव तत् रूट् अस्माभिः ज्ञातव्यं, यु गेट् द नौन् रूट्, प्रातिपदिकम् इति वदामः, नौन् रूट्, यु हेड् फस्ट् फैण्ड् द रूट्, संस्कृतपदे यदि नौन् तस्य सम्बन्धः, शब्दं सर्वं नौन् सम्बन्धः, यदि नौन् विषये किमपि करणीयं तस्य रूट् यु हेव् टु टेक् इट्, then there is a formula which you can apply, tadrishya ritiya idi vayam pashyamaha avagantum shaknumaha, mata apatyam apatyani, pustakam pustakani, apatyam apatyani, apatyanam,
अपत्यम इज द ऑफस्प्रिंग. दशरथस्य अपत्यम पुमान दाशरथी. अपत्यानाम अपत्यम पुस्तकम पुस्तकानाम अपत्यम अपत्यानाम नेत्रम नेत्राणाम गृहम गृहानाम एवं एतत् बहुवचनस्य अपत्यम इज ऑफस्प्रिंग. ऑफस्प्रिंग अपत्यम मीन्स टेकिंग केयर. अपत्यम इत्युक्ते ऑफस्प्रिंग पुत्रः भवतु पुत्री भवतु किमपि एतत् व्हाट इज हर नेम महाभारते द्रुपदस्य अपत्यं स्त्री द्रौपदी. अपत्यं स्त्री भवति अपत्यं पुत्रः अपि भवति. दशरथस्य अपत्यं पुमान दाशरथः. सो अपत्यं इस पार्वती. पर्वतस्य अपत्यं स्त्री पार्वती. एवं भवति अपत्यं इत्युक्ते ऑफस्प्रिंग सन् आर् डाटर् भवतु. अत्र वयं समापयामः.